यतायुधसमायुक्ताम् अर्धेन्दुपीतशेखराम् लोचनत्रयसंयुक्ताम् पूर्णेन्दुसदृशाननाम् पतशीपुष्पवर्णाभाम् सुप्रतिष्ठां सुलोचनाम् नवयौवनसम्पन्नाम् सर्वाभरणभूषिताम् सुचारुदर्शनाम् तद्वत् पीनोन्नतपयोधराम् त्रिभङ्गसालशमसधानाम् महिषासुरमर्दिनीम् मृणालयतशमस्पर्शदशबाहो समन्विताम् त्रिशूलं दक्षिणधेयं खड्गं चक्रं क्रमादध विक्रमाणं तथा शक्तिं दक्षिणेषु विचिन्तये एकतं पूर्णचापं च पाशमङ्कुशमेव च घण्टाम्बापरशुम्बापि वामतत्सन्निवेशये अधस्थानमहिषं तद्वत् दिशिरश्कं प्रदर्शये रक्तरक्तीकृताननं च रक्तविस्फुलितेशनं वेष्टितनागपाशेन भ्रूकुटिभीषणाननम् किञ्चित् दुर्धं तथा वामङ्गुष्ठं महिषोपरि देवस्तु दक्षिणं पादं समं सिंहोपरि स्थितम् स्तूयमानं च तद्रूपमवरत् सन्निवेशये प्रसन्नवदनां देवीं सर्वकामफलप्रदाम् उग्रचण्डा प्रचण्डा शिवचण्डोग्रचण्डनायिका चण्डा चण्डवती चैव चण्डरूपातिचण्डिका आविशक्तदृष्टा सततं परिवेष्टितं चिन्तये जगदाम् धात्री धर्मका